ज्योति ज्योतिरहमस्मि ज्योतिर्ज्वलति ब्रह्माहमस्मि योऽहमस्मि ब्रह्माहमस्मि अहमस्मि ब्रह्माहमस्मि अहमेवाहम् वाञ्जुहोमि स्वाहा अकार्यकार्यवकीर्णीस्तेनो भ्रूणः गुरुकल्पकः परुलोपामघमर्षणस्तस्मात् पापात् प्रमुच्यते रजो भूमिस्वमागुमुरोदयस्व प्रवदन्ति धीराः आक्रान् समुद्रः प्रथमे विधर्मम् जनयन् प्रजा भुवनस्य राजा वृषा पवित्रे अभिसानो अव्ये बृहत् सोमो वावृधे सुवान इन्दुः यातुधानानिरक्षः तेहस्य घ्नन्त्वनुजैर सत्यम् इन्द्रेषिता आद्यपस्य मत्सन्तु मा तत्सवृद्धिगदसौ करोति अन्वितेहम् कृतगुम्हभिः यो मे घोरमचीपाराद्यच्च उग्रात् प्रतिग्रहात् तन्नो वरुणो राजा पाणिना आत्यवमर्शतु सोऽहमपापो विरजो निर्मुक्तो मुक्तकिल्बिषः नाकस्य पृष्ठमारुह्य गच्छेत् ब्रह्म स लोकताम् यश्चाप्सु वरुणस्य पुनात्मघमर्षणः इमम् मे गङ्गे यमुने सरस्वति श्रुतुद्रिस्तोमगुंसचता परुष्णिया असिक्निया मरुद्वृधे वितस्तयार्जीकीये शृणव्याम् कृतम् च सत्यम् चाभीद्धात् तपसोऽध्यजायत ततो रात्रिरजायत ततः समुद्रो अर्णवः समुद्रादर्णवादधिसंवत्सरो अजायत अहोरात्राणि विदधद्विश्वस्य मिषतो सूर्या चन्द्रमसौ धाता यथा पूर्वमकल्पयत् दिवम् च पृथिवीम् चान्तरिक्षमथो सुवः यत्पृथिव्यागोरजस्वमान्तरिक्षे विरोदसि पर आजितासः अपनिन्यपापनिलायन्ताल्लयन्तान्यपापनिलायन्ताम् लयन्तामिति लयन्ताम् रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः अञ्जनानन्दनम् वीरम् जानकी शोकनाशनम् कपीशवक्षहन्तारम् वन्दे बोलो कार्यसिद्धिहनुमान् की सद्गुरुनाथ महाराज की।